श्रीयस्व जनार्दनः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। श्रीलक्ष्मीनारायणाभ्यां नमः। यजमानस्याः मातृदेवो भव। తల్లికి తండ్రికి ఆచార్యులకు దండం పెట్టుకోండి. హరి ఓం మాతృదేవో భవ పితృదేవో భవ ఆచార్య దేవో భవ అతిథి దేవో భవ। सर्वेभ्यो महाजनेभ्यो ब्राह्मणेभ्यो नमो नमः। आचम्य प्राणानाम्य अच्युताय नमः। गोविंदाय नमः। अच्युतानंद गोविंदाय नमः। हरे नमः। श्रीकृष्णाय नमः। श्रीकृष्ण परब्रह्मणे नमः। शुभाभिचारण्य शुभे शोभने मंगले मुहूर्ते तुभ्यां जम्बो द्विवे भरतवर्षे भरतखण्डे मनोहरक्षदिग्भागे सुधीरांगस्य उत्तरे प्रदेशे गंगावेण्यां गोदावरीनद्याद्य ब्राह्मण द्वितीय परार्धे श्री श्वेतवराह कल्पे वैवस्वत मन्वन्तरे कलियुगे प्रथम पादे जम्बो द्वीपे सकल देवता भगवत भागवत आचार्याणां सन्निधौ एवं श्री हरिहर देवालय मंडपे एवं श्री भोनीला समेत श्री अलवेल मंगावद्भावरी समेत श्री वेंकटेश्वर स्वामी सन्निधौ श्री गोदारंगनाथ स्वामी सन्निधौ एवं गुण विजय विशिष्टायां अस्यां शुभतिथौ अस्य यजमानस्य श्रीमान् विविधः नानाविध गोत्रोद्भवस्य नानाविध नामधेयस्य श्री विद्युत् कर्मागार शिट्टिका कार्मिक वर्गाणां वैकुंठापुर निवासिनां क्षेमस्थैर्यधैर्यवीर्य विजयारोग्य ऐश्वर्यार्थं धर्मार्थकाम मोक्ष चतुर्विध फलपुरुषार्थ सिद्ध्यर्थम आध्यात्मिकार्थ देविकार्थ दुर्ग्रावत्रे निवारणार्थं समस्त मंगलाव्याप्त्यर्थं मनो विलसता कामना सिद्ध्यर्थं च ज्ञान वैराग्य योग्यता सिद्ध्यर्थं च श्री गोदारंगनाथ स्वामिनः धनुर्मास व्रते संपूर्ण योग्यता सिद्ध्यर्थं सिद्धाशक्ति पयादि पंचामृत स्नानाभिषेक पूर्वक पूजाख्यं कर्म करिष्येत्। ओम शुक्लां भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्ते यस्य द्विरवक्त्राद्या पारिषद्या परश्वरं विघ्नं निघ्नन्ति सततं विश्वक्सेनं मम आश्रये। ओम आकलशे एष धावते पवित्रे परिशिच्यते तेषु वर्तते। श्री वेणुगोपाल स्वामिनः श्री गोदारंगनाथ स्वामिनः अभिषेक पूर्वक पूजा आख्यं कर्मणः स्वस्तिं भवन्तो ब्रुवन्तो कर्मणे स्वस्ति कर्मणे स्वस्ति कर्मणे स्वस्ति। संकल्पित श्री गोदारंगनाथ स्वामिनः कल्याणः अभिषेक पूर्वक पूजा आख्यं कर्मणः रुद्धिं भवन्तो ब्रुवन्तो कर्मरुद्यतां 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 क्षय्योरावणीमहे यज्ञाय यज्ञपदये दैवी स्वस्तिरस्तु नः मानुषेभ्यः ऊर्ध्वं जिगातु वेशजं नास्तद्विपरे चतुष्पदे। ओम शान्ति शान्ति शान्तिः। सहना भवतु सहनौ भुनक्तु वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शान्ति शान्ति शान्तिः। हमसे कुछ और है अभिषेकमो करिष्ये। हरि ओम गन्धद्वारां दुरादर्शां नित्यपुष्टां करेशनीं ईश्वरीं सर्वभूतानां त्वामेव भक्तये श्रियं। गोविंद गोविंद गोविंद। ओम तत्संयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपदे दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शं चतुष्पदे। ओम शान्ति शान्ति शान्तिः। ओम सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपाद स भूमिं विश्वतो भूत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदं सर्वं यद्भूतं यच्छवव्यं भूतामृतत्वशेषानः यदग्नेनातिरोहति एतावानस्य महिमा अतोऽध्यायारुश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वोदयपुरुषः पादोऽस्येहा भवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि तस्मात्
देवा यज्ञमतन्वत वसन्तो अस्यासीराज्यम् ग्रीष्मयज्ञस्य रक्तविः ओम आप्यायस्व समेधुते विश्वतः सोमवृष्णियम् भवावाजस्य संगते ओम सप्तास्यासन् परिदयः त्रिसप्तसमिदकृताः देवायज्ञं तन्वानाः अभग्नं पुरुषं पशुं तं यज्ञं परिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवानयजन्त साध्या ऋषयश्चे तस्माद्यज्ञाः सर्वभूतः समृद्धं ऋषदाज्यं पशुगुस्तागुश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञाः सर्वभूतः ऋतः सामानि जग्निरे चन्दागुंसि जग्निरे तस्माद् यजुस्तस्मादजायत तस्मादश्वा अजायन्त एकेजोपयाततः गावः जग्निरे तस्माज्जाता अजावयः यत्पुरुषं व्यददुः खलिलाभ्यकल्पयन् मुखं किमस्य कौबाहु काघोरोपादामुच्यते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरुतदस्यैद्वैश्यः पद्भ्यां शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्य आसीदन्तरिक्षं शीष्णोद्यौ समवर्तत पद्भ्यां भूमिर्दिशस्रोत्रात् तदा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु वारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदन्यदास्ते दाता पुरस्ताद्यमुदा जहार चक्रप्रविद्वान् प्रतिदस्रजस्रः त्वमेवं विद्वान् अमृतैः भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनागं महिमानस्तजन्ते यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः सम्भूतपृथिव्यैरसाच्च विश्वकर्मणस्तमवर्ततादि तस्य द्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु भारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदन्यदास्ते धाता पुरस्ताद्यमुदा जहार चक्रप्रविद्वान् प्रतिदस्रजस्रः त्वमेवं विद्वान् अमृतैः भवति नान्यः पन्था विद्यते यनाय एकान्ताय कल्याणनिधे निधेर्दिना श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मी वेङ्कटरमण गोविन्द गोविन्द दाता पुरस्ताद्यमुदा जहार चक्रप्रविद्वान् प्रतिशस्रजस्रः त्वमेवं विद्वान् अमृतैः भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यो आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्रैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे ह्रीश्च ते लक्ष्मीश्च पत्न्योः अहोरात्रे पार्श्वे नक्षत्राणि स्वरूपम् अश्विनौ व्याप्तम् इष्टं मनिशाना अमुं मनिशाना
सर्वं मनिषानः ॐ तत्संयोरारुणीमहे गातुं यज्ञाय घातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु वेचनं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तामवावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं नामस्तं पुरुषाणः स्वपूर्वां प्रथमद्याम् हस्तिनाथप्रबोधिनीं श्रियं देवीं भक्तये श्रीर्मा देवी जुषदां कांसोऽस्तुतां हिरण्यप्राः लक्ष्मीधरलाक्षानुदाक्षात् श्रीवत्सवत्सुते श्रीमङ्गलाय सर्वेषां श्रीरङ्गेशाय मङ्गलम् लक्ष्मी वेंकटरमण गोविंद गोविंद कांसोऽस्मितां हिरण्यप्राकारां आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं तस्मै स्थितां पद्मवर्णां त्वामिह बह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टां दारां तां पद्मिनीमेघं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां ऋणे आदित्यवर्णे तपसो विधातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसा दन्तुमायान्तरायाश्च बाह्या अलक्ष्मीः उपैतुमां देवजगत्कीर्तिश्च मनिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे शुक्तिपादामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वाण्यनुत मे गृहात् गन्धद्वारान् दुरादर्शां नित्यपुष्टां गरीशनीं ईश्वरीं सर्वभूतानां त्वामिह बह्वये श्रियं श्रीर्मे भजत अलक्ष्मीर्मे नश्यत मनसः काममागोतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीश्रेदां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्लीदवस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यत्कर्णीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तामवावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रबोधं गावो दास्योऽस्मान् विन्देयं पुरुषानहम् ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् अस्तु श्रीयस्वरस्तुरी वासनात् वासुदेवते श्रीयस्त्रीनाथाय देवराजाय मङ्गलम् गोविंद गोविंद ॐ शन्नो मित्रस्य वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म भविष्यामि
श्रुतं वदिष्यामि सत्यं वदिष्यामि तन्मामवद तद्वक्तारमवद अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः ॐ अदपुरुषो वै नारायणो कामयस प्रजा सृजेयेति नारायणात् प्राणो जायते मनः सर्वेन्द्रियाणि च कं वायुर्ज्योतिरापः विश्वस्य धारिणी नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते नारायणात् इन्द्रो जायते नारायणात् प्रजापतयः प्रजायन्ते नारायणात् द्वादशादित्या रुद्रा वसवः सर्वाणि च छन्दागुंसि नारायणादेव समुत्पद्यन्ते नारायणात् प्रवर्तन्ते नारायणे प्रलीयन्ते एतद्ऋग्वेदशिरो योधीते ॐ अदनित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः शक्रश्च नारायणः कालश्च नारायणः दिशश्च नारायणः विदिशश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः नारायण एवेदं सर्वं यद्भूतं यच्च वद्यं निष्कलङ्को निरञ्जनो निर्विकल्पो निराख्यातशुद्धो देवैको नारायणः न द्वितीयोऽस्ति कश्चित् य एवं वेद स विष्णुरेव भवति स विष्णुरेव भवति एतद्यजुर्वेदशिरो योधीते ओमित्यग्रे व्याहरेत् नम इति पश्चात् नारायणायेत्युपरिष्टात् ओमित्येकाक्षरं नम इति द्वे अक्षरे नारायणायेति पञ्चाक्षराणि एतद्वै नारायणस्याष्टाक्षरं पदम् यो ह वै नारायणस्याष्टाक्षरं पदमध्येति अनपब्रुवः सर्वमायुरेति विन्दते प्राजापत्यं रायस्पोषं गौपत्यं ततोऽमृतत्वमश्नुते इति च एवं वेद एतत् सामवेदशिरो योधीते प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् अकार उकारमकार इति तानेकदा समपरस्तदोदमिति यमुक्त्वामुच्यते योगी जन्मसंसारबन्धनात् ॐ नमो नारायणायेति मन्त्रोपासकः वैकुण्ठभुवनलोकं गमिष्यति तदिदं परं पुण्डरीकं विज्ञानघनं तस्मात् स्थगितापमात्रं ब्रह्मण्यो देवकीपुत्रो ब्रह्मण्यो मधुसूदनो सर्वभूतस्थमेकं नारायणं कारणरूपमकारपरब्रह्मो एतत्सदर्वशिरो योधीते प्रातरधीयानो रात्रिकृतं पापं नाशयति सायमधीयानो दिवसकृतं पापं नाशयति सायं प्रातरधीयानो पापो भवति सायमधीयानो दिवसकृतं पापं नाशयति
वयं भ्रातरदीयानो पापो पापो भवति माध्यं दिनमादित्याभिमुखो दीयानः पञ्चपादकोपपादकात् प्रमुच्यते सर्ववेदपारायण पुण्यं लभते नारायण सायमस्ते वायो त्वामेव प्रत्यक्षं ब्रह्मासीत् त्वामेव प्रत्यक्षं ब्रह्मावादिशं हृदमवादिशं सत्यमवादिशं तन्मामावीत् तद्वक्तारमावीत् आवीन्मा आवीन् वक्तारम् ॐ शान्ति शान्ति शान्तिः ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् तत्सम्यो रावृणीमहे गातुं यज्ञाय गातुं यज्ञवदये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः सहस्रपुरुषा सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद स भूमिं विश्वतो हृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदं सर्वं यद्भूतं यच्छव्यम् उदावृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अतो ज्यायागुश्च पूरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वौ दैत्पुरुषः पादोऽस्येहाभवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अपि तस्मात् विराट जायत विराजो अधिपुरुषः स जातो अत्यरिष्यत पश्चात् भूमिमधो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्य श्रीराज्यम् ग्रीष्मयुग्मस्य रक्तभिः सप्तास्य सम्परिदयः त्रिसप्तसमिदकृताः देवा यज्ञं तन्वानाः अवर्णन् पुरुषं पशुं तं यज्ञं परिप्रोक्षन् पुरुषं जातमग्रतः तेन देवाय जन्ता साध्या ऋषयश्चे तस्मात् यज्ञः सर्वमुदः समृतं वृषदाज्यं पशुकुस्ताकुश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्मात् यज्ञः सर्वमुदः ऋतः सामानि जग्निरे चन्दागुंसि जग्निरे तस्मात् भयन् मुखं किमस्य कौ बाहु कावोरुपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरुतदस्यैद्वैश्यः पद्भ्यां शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तत पद्भ्यां भूमिर्षस्त्रोत्रात् तदा लोकान्मकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु भारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदन्यदास्ते दाता पुरस्ताद्यमुदा जहार चक्रप्रविद्वान् प्रतिशस्त्रजस्रः त्वमेवं विद्वान् अमृत इह भवति नान्यत्पन्दायनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः
तानि धर्माणि प्रथमान्यासन् हे हनाकं महिमानः सजन्ते यत्र पूर्वे साध्याः सन्ति देवाः अद्य सम्भूत पृथिव्यैरसाः च विश्वकर्मणः समवर्धतादि तस्य द्रष्टाविदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् त्वमेवं विद्वानमृतैः भवति नान्यत्पन्दा विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यो आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्रैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे ह्रीश्चते लक्ष्मीश्च पत्न्योः अहोरात्रे पार्श्वे नक्षत्राणि वरूपम् अश्विनौ व्यात्तम् इष्टं मनिषानः अमुं मनिषानः सर्वं मनिषानः ॐ तत्संयोरावृणीमहे गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः नवामसो ममराधीयतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानावेव सिन्धुं दिरितात्यग्निः ॐ अग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तामवावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां प्रथमद्यामस्ति नादप्रबोधिनीं श्रियं देवीं पह्वये श्रीर्मा देवी जुषताम् कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां त्वामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमेघं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या लक्ष्मीः उपैतु मां देवसखकीर्तिश्च मनिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे शुक्तिभासामलां ज्येष्ठां लक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वाण्यनुगमे गृहात् धनद्वारान् दुरादर्शान् नित्यपुष्टान् करीशनीम् ईश्वरीं सर्वभूतानां त्वामिहोपह्वये श्रियं श्रीर्मे भजत लक्ष्मीर्मे नश्यत मनसः काममागोचं वाचः सत्यमशीमहि पशूनां रूपमन्यस्य मयि श्रीश्वेतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्लीदवस मे गृहे
निच देवीर्मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो नमावः आर्द्रां यत्करिणीं निष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो नमावः ताम् अवावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रबोधं गावो दास्योऽश्वान् विन्देयं पुरुषानहम् ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ఇప్పుడే పూలు వేసిన ఇగో ఇందులో పెట్టు ఇందులో పెట్టి తీసుకోపోను కొంచెం పసుపు ముద్దు ఇంకొంచెం కావాలా అది ఇచ్చిందా చిన్న తులసి మాల చిన్న తులసి దళాలు అదే ॐ सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपाद स भूमिं विश्वतो भूत्वा अत्यतिष्ठदशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्धूतं यच्छवव्यम् उतामृतत्वशेषानः यदन्नेनातिरोहति एतावानस्य महिमा अतोऽध्यायागुश्च पूरुषः पादोश्च विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्द्वै पुरुषः पादोस्तेह भवात्पुनः ततो विश्वं पत्रावत् शासनामशने अभि तस्मात् विराड जायत विराजो अधिपुरुषः पश्चात् भूमिमदो पुरः यत्पुरुषेण हविषा देवा यज्ञमदन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्म इत्मस्य रद्दविः सप्तास्यासन् परिदयः त्रिसप्तसमिदकृताः देवा यज्ञम् तन्वानाः अबध्नन् पुरुषं पशुम् तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा यजन्त साध्यादुषयश्च ये तस्माद्यज्ञाः सर्वभूतः संवृतं वृषदाज्यं पशुगुस्तागुश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञाः सर्वभूतः ऋतः सामानि जग्निरे चन्दागुंसि जग्निरे तस्माज्जाता अजाहयः यत्पुरुषं यददुः कदिदाभ्यकल्पयन् मुखं किमस्य कौ बाहु का भूरुपादा उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः पूर्वतस्यैद्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत
मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षम् शीर्ष्णोद्योत्समवर्तत पद्याम्बुनिर्जस्त्रोत्रात् तदा लोकागमकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु भारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदन्यदास्ते दाता पुरस्ताद्यमुदा जहार चक्रप्रविद्वान् प्रतिजस्रजस्रः त्वमेवं विद्वान् अमृतैः भवति नान्यस्पन्दायनाय विद्यते यज्ञेन यज्ञमेदं तदेवाः तानि धर्माणि प्रथमान्यासन् तेनागं महिमानस्य दन्ते यत्र गोर्वे साध्यास्सन्ति देवाः गोविन्द गोविन्द పదవి 2 ఇష్టం कस्तूरी वासनात् वासितो रसे प्रियस्तु गिरिनाथाय देवराजाय मङ्गलम् कमलाकुचकस्तूरी कर्तमाङ्कितवक्षसे यादवाद्रिनिवासाय सम्पत्पुत्राय मङ्गलम् नीलाचलनिवासाय नित्याय परमात्मने सुभद्रा प्राणनादाय श्रीजगन्नाथाय मङ्गलम् सोत्तिष्ठमालिका बन्धगन्धबन्धुरजिष्णवे विष्णुचित्तधनोजाये गोदाये नित्यमङ्गलम् श्रीनगर्यां महापुर्यां ताम्रपर्णी उत्तरीतटे श्रीचन्द्रणे मूलधाम्ने जडगोपाय मङ्गलम् तेजो वा सैन्यनाथो वा श्रीपतिर्वेत्ति साक्षिते विसर्क्याय महाप्राज्ञे भाष्यकाराय मङ्गलम् तुलामूलावधीर्णाय दोषिताखिलसूरये सौम्यजा मातृमणये शेषां छायास्तु मङ्गलम् हरि ओं तद्विष्णो परमं पदं सदा पश्यन्ति सूरयः दिवि वचक्षुरादतं तद्विप्रासो विपन्यवो जाग्रवागं सस्यविन्धने विष्णोर्यत्परमं पदं पर्याप्त्य अनन्तरायाय सर्वस्तोमोदिरात्र उत्तममहर्भवति स्याप्त्यै सर्वस्य नित्यै सर्वमेव तेनाप्नोति सर्वं जयति ॐ नारायणाय विद्महे वासुदेवाय धीमहि ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि ॐ निरञ्जनाय विद्महे निराभासाय धीमहि ॐ महादेव्यै च विद्महे श्रीभूसख्यै च धीमहि ॐ वज्रणकाय विद्महे तीक्ष्णदग्गुष्ट्राय धीमहि ॐ सुदर्शनाय विद्महे महाज्वालाय धीमहि ॐ तत्पुरुषाय विद्महे सुवर्णभक्षाय धीमहि गरुडप्रचोदयात् देवदेवस्य नन्दभोगोऽस्तु